श्रीगणेशाय नमः। अथ श्री दरिद्रनाशन विष्णु स्तोत्रम्। मार्कण्डेय उवाच। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायतीक्ष्णं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान्नादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायतीक्ष्णं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान्नादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं
नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नाधिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नाधिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं
नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं
तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि शेते भगवान् नाधिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवम् यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं
नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि सेते भगवाननादिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं
नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि शेते भगवान् नाधिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधरमीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परं पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयो दधौ सुरः पुरा हि शेते भगवान् नाधिकृत् क्षीरोदवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीविष्णुदेवार्पणमस्तु।